रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ वचसा गृह्णामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शरणं प्रपद्ये। नमस्वभायै सभ्यः च श्री आदिशंकर भगवत्पादानां जयन्ती निमित्तं भवतां कृते श्री बालवेद पाठशाला पक्षतः लघुनाटकं प्रदर्शयामः। रामायणं वाल्मीकि महर्षिः रामायण महाकाव्यस्य माध्यमेन जगतः धर्ममार्गे मार्गदर्शनार्थं वेदानां सारांशः धर्ममूर्तये प्रतिरूपं श्रीरामचन्द्रस्वामिनां जीवितवृत्तान्तेन लोकाय दत्तं। कति युगानि विदितानि चेदपि रामायणस्य प्रासंगिकता वर्धते। रामायणवासस्य उत्सवख्याभागत्वेन मम भाषा संस्कृतदलस्य च छात्राः रामायणस्य अत्यन्तं महत्त्वपूर्णघटना संक्षेपरामायणम् इति कथाभागं सर्वेषाम् आशीर्वादेन भवद्भ्यः उपस्थापयन्ति। पूर्वं राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणम् बाली निग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावण कुम्भकर्णहननम् एतश्री रामायणं। सीता पिता
पृथ्वीश्वरः मम कथापात्रस्य नाम नामानि अहल्या मारीचः मम नाम चक्रवर्तिः मम कथापात्रस्य नाम वाली मम नाम रुद्रेश्वरः मम कथापात्रस्य नाम सुमित्रा मम नाम श्रीनिधि मम कथापात्राणां नामानि विश्वामित्रः अगस्त्यः भरद्वाजः कुलगुरुः वसिष्ठः मम नाम शिवनेशः मम कथापात्रस्य नाम ऊर्मिला श्रीनिवासः मम कथापात्रस्य नाम रामस्य अनुजः लक्ष्मणः मम नाम श्रीनिवासः मम कथापात्रस्य नाम भरतः मम नाम हेमन्तः मम कथापात्रस्य नाम रामदूत आञ्जनेयः मम नाम अनन्तेशः मम कथापात्रस्य नाम जटायु मम नाम सूर्यः मम कथापात्रस्य नाम लङ्काधिपतिदशमुख रावणः मम नाम पूर्णः मम कथापात्राणां नामानि नाटकी शूर्पणखा राजसी मम नाम युवः मम कथापात्राणां नामानि गुहः सुग्रीवः मम नाम त्यागराजः मम कथापात्राणां नामानि अन्तर शबरी लङ्काधिपतिदशमुखरावणस्य पुत्रः इन्द्रजितः मम नाम शिवदीक्षकालेशः मम कथापात्रस्य नाम शत्रुघ्नः मम नाम प्रणवः मम कथापात्राणां नामानि दशरथमहाराजा विभीषणः मम नाम धनुषः मम कथापात्रस्य नाम रामचन्द्रः मम नाम ऋषिकेशः मम कथापात्रस्य नाम सीता